जय श्री कृष्णा। हम अभी अपने एकादशी की गीता पाठ कृष्ण भगवान जी को समर्पित करते हैं। बहुत बहुत धन्यवाद कृष्ण भगवान जी कि हम गीता पाठ पढ़ पा रहे हैं और हमारी गलतियों को माफ़ करें। सरोज भाभी, आप शुरुआत करिए। ओम श्री परमात्मने नमः। अथ प्रथम अध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे संवेतायुत्सवः ममकाः पाण्डवश्चैव किमकुर्वत् संजय। संजय उवाच दृष्ट्वा तु पाण्डवनीकं गूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पश्येतां पाण्डवपुत्रेण आचार्यमहति चं गूढं द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र सुरमहेश्वासा भीमार्जुन समयुधि योधान विराटश्च द्रौपदश्च महारथ। दुष्टकेतुश्चिकितानः काशीराजश्च वीर्यवान् पुरुजित कुन्तीभोजश्च शैवश्च नरपुङ्गवः। युद्धमनुश्च विक्रान्त उत्तमजश्च वीर्यवान् सुभद्रे द्रौपदेयश्च सर्व एव महारथ। अस्माकं तु विशिष्ट एतानि बोधो द्विजोत्तमो नायिका मम सन्न्यास संज्ञार्थतान् ब्रवीमिति। भवन् भीष्मश्च कर्णश्च समतिञ्चय अश्वत्थामा विकर्णश्च सोमदन्तिस्तथैव च अन्ये च भवसुरमदर्थतक्तजीविताः नानाशस्त्रप्रहारणा सर्वे युद्धविशारदा। अपर्याप्तं तन्मास्मकं बलं भीष्माभिरक्षितं पर्याप्तं तद्मेतासं बलं भीमाभिरक्षितम्। आयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य स जनहर्ष कुरु बुद्ध पितामह सिंहनादं विनादोच्च शङ्खं दद्म प्रतापवान्। तथा शङ्खश्च भार्यश्च स्वर्णबाणकगौमुखाः सहस्येभ्यः हनन्त स शब्दस्तु मूलभवत्। ततः स्थैर्यहरैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खं प्रदधमत्। पाञ्चजन्यं हृषीकेशं देवदन्तं धनञ्जय पाण्डवं दद्म महाशङ्ख भीमकर्माबुकधरः। अनन्तबीजं राजा कुन्तीपुत्र युधिष्ठिरः नकुलः सहदेवश्च सुगः मणिपुष्पकौ काशश्च परमेश्वास शिखण्डी च महारथा धृष्टद्युम्नो विराटश्च सात्विकश्च पराजिताः। द्रौपदेयश्च सर्वशः पृथ्वीपते सौभद्रश्च महाबाहुः शङ्खधनुः पृथक् पृथक्। सघोषे धातराष्ट्रान् हृदयानि बधारयत् नभश्च पृथिवी चैव तुमुलव्यनुनादयन्। अथ व्यवस्थिता दृष्टधातराष्ट्रान् कपिध्वजः प्रवृत्त शस्त्र सम्पादि धनुरुद्यम पाण्डवः। ऋषिकेश तदा वाक्यमिदमहमहीपते। अर्जुन उवाच सेनायोरुभयोर् मध्ये रथं स्थापयेच्युत यावेदेतान् निरीक्षेऽहं युद्धकामान् वस्थितान् कर्मया सह योद्धव्यमस्मिन् रणसमुद्यमे। यत्समख्ये नवेऽहं बख्येऽहं यत्र समागताः धातराष्ट्रस्य दुर्बुद्धिर्युद्धे प्रियचिकित्सवः। संजय उवाच एवमुक्तो ऋषिकेशो गूढाकेशेन भारत सेनयोरुभयोर् मध्ये स्थापयित्वा रथोत्तमम्। भीष्मद्रोणप्रमुखतः सर्वशं च महीक्षितम्। उवाच पार्थ पश्येतान् समवेतान् कुरुनिति। तत्र पश्यतु स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीस्तदा ससुरान् सहदश्चैव सेनयोरुभयोरपि। तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धुवस्थितान् कृपया पर्यभिष्टविषीदन्तं ब्रवीत्। अर्जुन उवाच दृष्ट्वा मम स्वजनं कृष्ण युत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति। वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्त्रंसते हस्तात् त्वचैव परिदोहते। न च शक्नुम्यं स्थातुं भ्रमतीव चेह मनः निमित्तानि च पश्यामि विपरीतानि केशव। न च श्रेयोऽनु पश्यामि हत्वा स्वजनमाह्यव। न काञ्चे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगे जीवितेन वा। यसामर्थे काञ्चितं नो राज्यं भोगा सुखानि च इमेव स्थिता युद्धे प्राणं सत्यक्त्वा घनानि च। आचार्य पितरः पौत्रस्तथैव च पितामह मातुलाः ससुराः पौत्रः श्यालः सम्बन्धिनस्तदा। एतन्न हत्तुमिच्छामि हेतोऽपि मधुसूदन पितृलोक्यराजस्य हेतोः किं न मही कृते।
निहत्य धार्तराष्ट्रान्नः का प्रीतिश्च जनार्दन पापमेवाश्रयेदस्मन् हत्विदाना तथायिनः तस्मन्नर्हा वयं हन्तु राष्ट्रराष्ट्रान् बान्धवान् स्वजनं हि कथं हत्वा सुखी न स्याम माधवः यद्यप्यति न पश्यन्ति लोभपहतचेतसः कुलक्षये कृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापदस्मान्निवर्तितं कुलक्षये कृतं दोषं प्रपश्यद्भिः जनार्दन कुलक्षये प्रणशयन्ति कुलधर्मः सनातनः धर्मे नष्टं कुलं कृष्णम् अधर्माभिर्भवति अधर्माभिर्भवत् कृष्ण प्रदूष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णशङ्करः नरको शङ्करो नरका एव कुलज्ञानं कुलस्य च वतन्ति पितरः संलुप्तपिण्डदकत्क्रियाः दोषे रेते कुलज्ञानं वर्णशङ्करकारकैः उत्साध्यते जातिधर्मः कुलधर्मश्च शाश्वतः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियन्तं वासो भवतीत्वनुशुश्रमः ओहो बत्त महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रीतिकारं शस्त्रं शास्त्रपाणयः धार्तराष्ट्ररणे हनुस्तन्मे किमतरं भवेत् संजय उवाच एवं उक्तार्जुनः सङ्खीरथोपस्थो उपविशद् विसृज्य सांसरं चापं शोको संविग्रमानसः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायोगशास्त्रे श्रीकृष्ण अर्जुन संवादे नाम कृष्ण अर्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोध्याय। हरि ओम तत्सत्। Chapter 2. Now chapter 2 is starting. हाँ जी। ओम श्री परमात्मे नमः। अथ द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाविष्टम् अश्नु पुनाकुलेक्षणं विषीदन्मिदं वाक्यम् उवाच मधुसूदन। श्रीभगवान् उवाच कुतस्त्वाकस्मन्निदं विस्मयसमुपस्थितम् अनार्यदुष्टमः स्वर्गम् अकीर्तिकरम् अर्जुन। क्लैब्यं माशं गमः पार्थ नैत्यत्युपपद्यते शुद्धं हृदयदौर्लभ्यं तयोत्तिष्ठ परन्तप। अर्जुन उवाच कथं विस्महं संख्ये दुर्रं च मधुसूदन श्रीपतियोष्यामि पूजाः हरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भक्तुं गच्छमपि यः लोके हत्वात् कामास्तु गुरुर्निहेव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतु दिग्य कतरनो गरियो यद्वा जयमेदि वा नो जयु यानेव हत्वा न जिजीविषाम स्थिते वस्थिता प्रमुखे धार्तराष्ट्र काल्पने दोषोपहत स्वभाव पृच्छामि त्वां धर्मसम्मूढचेता यच्छ्रेयशानिष्टं ब्रूहि तन्मे शिष्यतेऽहं साधि मां त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्याद् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वशपत्नमिदं राज्यं सुराणापि च आधिपत्यं। संजय उवाच एवमुक्तः ऋषिकेशं गुडाकेश परन्तप नरत्सैति गोविन्दं त्वतुष्णीं भवः। तमुवाच ऋषिकेश प्रसन्नीव भारत सैन्योरुभयोर्मध्ये विषीदन्मिदं वच्च। श्रीभगवान् उवाच अशोचान् वशोचत् सम्प्रजावादं भाषसे गताशु नश्च नानुशोचति पण्डिता न तेऽहं जातु नाशं न त्वं न मे जनाधिपा न चैव न भविष्यामः सर्वे वयमतः परम्। देहेऽस्मिन् देहे कौमारमिव न जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रा स्पास्तु कौन्तेय शीतोष्ण सुख दुःखदः आगमापायनो नित्यास्तितिक्षस्व भारत येन न व्यथन्ते ते पुरुषं पुरुषः सव सम दुःख सुखम धीरम स्वमित्ताव कल्पते नास्तो विदते भावो ना भावो विदते सतः उभिरपिजिष्टोन्तस्तनुयश तत्त्वदर्शिभिः अविनाशी तु तद्विधि येन सर्वमिदं ततं विनाशमव्ययशास्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्यशोक्ता शरीरिण अनाशिनो प्रमेश्य तस्मादुद्देश्य भारत यवनं वेत्ति हन्तारं यश्चिन्मन्यते हतम् उभयतो न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन्नायं
भूत्वा भवितवान् भूय अजो नित्यः स्वास्थ्योऽयं पुराणो न नित्यः न माने शरीरे वेदा विनाशं नित्यं येनं जवाम्यं कथं स पुरुषः पार्थ कं नात्यपि हन्ति कम् आशांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा सर्वाणि विहाय जीर्णानि शय्याति नवानि देहि नैनं छिदन्ति शस्त्राणि नैनं दहति पावक न चैनं कृणन्ति आपो न शोषति मारुतः अच्छोदयमदाहोऽयमक्लोदशोष्यैव च नित्यस्वगतस्थाणु न चोल्यं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्यमुच्यते तस्मादेवं विदुत्वेनं नानुशोचतुमर्हसि अथ चैनं नित्यजातं नित्यं वा मनुष्यमतं तथापि त्वं महाबाहो नेहं शोचतुमर्हसि जातस्य ध्रुवो मृत्युधर्म जन्मृतस्य च तस्मात् परिहार्यर्थे न त्वं शोचतुमर्हसि अव्यक्तादीनि भुक्तानि व्यक्तनिधानि भारत अव्यक्तनिधानेव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्वति तथैव चान्य आश्चर्यवच्चन्मन्यः शृणोति श्रुत्वा एनं वेद न चैव कश्चित् देहि नित्यम् अर्धोऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचतुमर्हसि स्वधर्मपि चावेक्ष्य न विकम्पतुमर्हसि धर्मादियुद्राश्रयं सत्यस्य न विद्यते यदृच्छया चोत्पन्नं सर्वद्वारं पामृतं सुखिनः क्षत्रियाः पार्थ लभते युद्धमिदृशम् अथ च त्वमिमं धर्मं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्ति च हित्वा मा पश्यसि अकृति चापि भूतानि कथयन्ति ते व्यां स्वाभाविकस्य च कीर्तिर्मरणादतिरिच्यते भयादनादुत्तमस्य त्वां महारथा येषां च तद्भवतो भूत्वा यास्यसि लाघो अवांच बाधांच बहून् भविष्यन्ति तवाहिता निन्दस्त सामर्थ्यं ततो दुःखं नो किं हतो वा प्रपश्य स्वर्गं जित्वा वा मुच्ये महिं तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुख दुःखे समे कृत्वा लाभालाभो जया जयो ततो उद्धाय युज्यस्य नियम पाप्मा पश्यसि येषां ते विता सांख्ये बुद्धियोगति मां शृणु बुद्धियोगा युक्तो या पार्थ कर्मण्यं प्रहास्यसि नेहा विक्रमणासोऽस्ति प्रत्यायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायित्मिका बुद्धिरेके कुरु नन्दन घोषाकहन्ताश्च बुद्धिव्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त विपश्चित वेदवादरत पार्थ नानस्तुतिवादिनः कामत्वना सर्पराजन् कल्पप्रदां क्रियाविशेषणं भोलां भोगेश्वरं गतिं प्रति भोगेश्वर प्रसक्तानां तया चेतसां व्यावसायिक का बुद्धि समाधो न विद्यते त्रिगुण विषय वेदानस्तुगुण भवार्जुन निधनो नित्यस्तो निरक्षम आत्मवान यावन् उदपाने सतत संप्लुतोदके तावन् सर्वेषु वेदेषु ब्राह्मणस्य विजानीतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर्मा ते समस्त कर्मणि योगस्थ कुरु कर्माणि संयम त्यक्त्वा धनञ्जय सिद्धिसिद्ध्यो समभूत्वा समत्तं योगुच्यते दरेण हवरं हवरं कर्म बुद्धियोगा धनञ्जय बुद्धो सर्वमिच्छ कृपणा फल है तब बुद्धियुक्तो जहाति है उभय सुख दुष्कृते तस्माद् योगाय युज्यस्य योग कर्मसु कौशलम कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मन्न विनिर्मुक्ता पदं गच्छन्ति नाम्यहम् यदा ते मोहकलिलं बुद्धिवती तरिष्यति तदा गतासि निद्रेदं सुरस्य सुतस्य च सुत्तिविप्रपन्नादे यदा स्थायति निश्चला समादावचला बुद्धिस्तदा युग्मा पश्यसि अर्जुन अच्छा स्थित प्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थिति की प्रभाषित की मासित वर्जित किम श्री भगवान वाच जहाति यदा कामान सर्वान् पात्मनोगतान् आत्मनेवात्मना तुष्टः स्थितप्रज्ञस्य तदोचते दुःखेषु द्विगुणा सुखेषु विगतस्पृह वितरागभय क्रोधः स्थितिर्मुनिरुच्यते यः सत्रान् तत्प्राप्य शुभाशुभं नाविदन्ति न दृष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा सगते चायं कुर्माङ्गनीय सर्वस्य इन्द्रियाणि इन्द्रियार्थे भस्तस्य प्रज्ञा प्रतिष्ठिता विषयाविनिवर्तन्ते निराहारस्य देहिनः रसवजं रसोपस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथिनि हर्तिं प्रश्ब्रह्मणः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशी यशेन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यातो विषयान् पुरुषः संगते सुखायते संगात् संजते कामः कामात् क्रोधो विजायते
क्रोधात् भवति समोह समात् समृद्धि विमर्मः समृद्धिभ्रष्टात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषव्यक्तिस्तु विषयेन्द्रियश्चरन् आत्मवैश्वर्यविधि आत्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरसोपजायते प्रसन्नचेतसो हर्षो बुद्धि परिवर्तिष्ठते नास्ति बुद्धियुक्तस्य न चायुक्तस्य भावना न चाभयस्य शान्ति शान्तस्य कुतः सुखम् इन्द्राणि हि च यन्मनो नु विद्यते तदस्य हर्ति प्रज्ञां वायुनामिमाभषि तस्मात् दर्श्य महाभावो निगृहीतानि सर्वस्य इन्द्रियाणि इन्द्रियार्थे भ्रष्टस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यते मुने अपूर्यमाणम् अचलं प्रतिष्ठं समुद्रमाप प्रशन्ति यद्दत् त्वदत्कामायं प्रशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामन्य सर्वान् विहाय सर्वान् मांसते निष्फलः निर्ममो निरङ्कार स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति इत्युक्त्वा सायमन्तकालोऽपि ब्रह्मनिर्वाणमृच्छति ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्य योग नाम द्वितीय अध्याय ओम श्री कृष्ण अर्पणस्तु ओम श्री परमात्मने नमः अथ तृतीयो अध्याय अर्जुन उवाच जयासि चेत कर्मणस्ते मत्ता बुद्धि जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रणेन वाक्येन बुद्धिं मोहयसि मे तदिकं वद निश्चित्य हम आपनियाम एक मिनट श्री भगवान वाच लोकेश लोकेस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया न ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणां नारम्भान् निष्कर्यं पुरुषोऽश्नुते न च शंसनादेव सिद्धिं समधिगच्छति न हि कच्चित् क्षणमपि जातु तिष्ठत्य कर्म कारते हर्ष कर्म सर्वप्रकृतिर्जयगुणे कर्मेन्द्रियाणि संयमयास्ते मनसा स्मरण इन्द्रियार्थान् विमूढात्मा मिथ्याचर स उच्यते यस्य त्वेन्द्रियाणि मनसा नियमार्भर्ते अर्जुन कर्मेन्द्रिय कर्मयोगम अशक्त स विशिष्यते नियतं कुरु कर्म त्वं कर्म जय है कर्मण श्री यात्रा पिछा तेन प्रसिद्धियत कर्मण यथा कर्मणो यंत्र लोकोयम कर्म बंधन तदर्थम कर्म कौन्तेय मुक्त संघ समाचर स यज्ञ प्रजा सुष्टा प्रवाच प्रजापति अनंत प्रश्वध्वमेश उपस्थित काम देवान् भावयतानेन तेजवा भावयन्तु वः परस्परं भावयन्तस्य परमवाप्यस्त इष्टानुभोगानि वो देवा दास्यन्ते यज्ञ भाविता ते दितान् प्राप्तेभ्यो यो भुङ्क्तेस्तेनैव स यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिलीवशे भुञ्जते ते त्वघं पापा ये पञ्चात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भव यज्ञात् भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवृत्तं चक्रं नानुवर्तयति यः अज्ञाविन्द्या रामो मोघं पात स जीवति यस्त्वात्मरतिरेव स्यादात्मतृप्तश्च मानव आत्मनेव च सन्तुष्टस्तस्य कार्य न विद्यते नैव तस्य कृतेनार्थो न कृते न कश्चन न चास्य सर्वभूतेषु कश्चित् दत्तव्यपाश्रयः तस्मात् सक्तः सततं कार्यं कर्म समाचर अशक्तो ह्यचन कर्म परमाप्नोति पुरुषः कर्मणो हि संसिद्धिम् आस्थिता जनकादय लोकसंग्रहमेवापि स्पश्यन् कर्तुमर्हसि यदेदाचरति तस्य तत्देवतरो जनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थस्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानाव्यात्माव्याप्तं भक्त्योश्च च कर्मणि यदि हयां न वर्तेयं जातु कर्मणे तन्द्रित मम वर्तानुवर्तन्ते मनुष्यपात् सर्वशः उत्सिदेयुरिमे लोका न कुर्यां कर्म चेदहं संकृष्य च कर्ता सम उपन्या इमा प्रजा सक्ता कर्म विद्वांसो यथा कुर्वन्ति भारत कुर्यान्निना सक्ता सक्तस्य
श्री कृष्ण लोक संग्रम न बुद्धि भेदम जनयेद ज्ञानम कर्म संगिनाम जोशेत सर्कर्माणि विद्यानित्य समाचरण प्रत्ययमानानि गुणे कर्माणि सर्वस्य अहंकार विमूढ़ात्मा कर्ता हमिति मन्यते तत्वितु महाभावो गुणकर्म विभागयो गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृते गुणसमूढ़ा सज्जते गुणकर्मसु तान् कृत्सन् विदो मदान् कृत्सन्निन् विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्यात्मचेतसा निरास्ति निर्ममो भूत्वा युधस्य विगतज्वर ये मे मतमिदं नित्यम् अनुष्ठितन्ति मानवा सदावन्तो न श्रूयन्तो मुच्यन्ते तेऽपि कर्मभिः एतद्भय श्रूयन्तो नानुतिष्ठन्ति मे मतं सज्ञानविगुणांश तान् विद्धि नष्टान् चेत्स सदृशं चेष्टे स्वस्या प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहं किं करिष्यति इंद्रियेन्द्रियाश्रद्धे रागदोषो व्यवस्थितो तेनस्मागच्छतो हास्य परिपन्थिनो श्यांसो धर्मो विगुण परधर्मात्म सनुष्ठिता स्वधर्मे निधम श्रेय परधर्म भयावह अर्जुन वाच अत्यंत प्रोक्तोयम पापम चरति पुरुष अनिच्छनपि वाष्णेय बलादियो नियोजित श्री भगवान वाच कामेश क्रोधेश रजोगुण समुद्भव महाशनो महापापमा विघ्नमिह वैरिणम धूमेनावृत्य वह्निर् यथा दृशो मलेन च यथोल वैनावृतो गर्भस् तथा तेन धूमावृतम् आवृतं ज्ञानमेतेन ज्ञाननित्य वैरिणा कामरूपेण कौन्तेय दुष्पुराणलेन च इंद्राणि मनोबुद्धि साधिष्ठान मुच्यते एतद् विमोहते ज्ञानमावृत्तदेहिनम् तस्मात् तम् इंद्रियाणो नियम भरतर्षभ आपन्नं प्रजिह्वनं ज्ञान विज्ञानाशनम् इंद्रियाणि पुनाहुर् इंद्रियभ्यः परं मनसस्तु परा बुद्धिर् यो बुद्धे परस्तस्तु स एवं बुद्धे परं बुद्ध्वा संसद्भ्यात्मानमात्मना ये सत्तु महाभावो कामरूपं दुरासदम् ओम तस्दिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे नाम वीना भाभी आप पढ़ेंगे चौथा अध्याय। हाँ दीदी। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीताथ चतुर्थो अध्यायः। श्री भगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्यं विवस्वान्मनवे प्राह मनोरिक्ष्वाकमिव्रवीत् एवं परं प्राप्तम् इमं राजर्षयो विदुः स कालेन मेता योगो नष्टः परन्तप स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं हेतुदुत्तमम्। अर्जुन वाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेद परन्तप अजोऽपि सन्नभ्यात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यमिवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभय क्रोधा मन्मया मामुपाश्रितः देवो ज्ञान तपसा पूता मद्भावमागता ये यथा मां प्रपद्यन्ते तां तथैव भजामि मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः काञ्चन कर्मणां सिद्धिं यजन्त यदेवता क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्यवर्णमया शिष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययं न मां कर्माणि लिम्पन्ति न कर्म फले स्पृहा इति मां योगी जानाति कर्मभिर्न न बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम्
किं कर्म किम कर्मेति कवयोऽप्यत्र मोहिता तत्ते कर्म प्रेक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यपि बोद्धव्यं च विकर्मणः कर्मणश्च बोद्धव्यं गहना कर्मणो गति कर्मण्य कर्म यः पश्येद कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्त कृष्ण कर्मकृत् यस्य सर्वे समारम्भा काम संकल्पवर्जितः ज्ञानाग्निग्ध कर्माणं तमाहु पंडितं बुधा त्यक्त्वा कर्मफलाशङ्क्यं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रह शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषं यद्दक्षालाभ सन्तुष्टो द्वन्द्वातीतो विमत्सर समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः स कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर् ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपगुह्यति श्रोतानीन्द्रियाण्यन्ये सम्यक् माग्निषु गुह्यति तद्दादान् विषयान्यन्य इन्द्रियाग्निषु गुह्यति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नो गुह्यति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा परे स्वाध्याय ज्ञानयज्ञाश्च यतय संशितव्रताः अपाने गुह्यति प्राणं प्राणे पानं तथा परे पानापानगतिरुद्ध्वा प्राणायां परायणः अपरे नियताहारा प्राणान् पानेषु गुह्यति सर्वप्येते यज्ञविदो यज्ञश्च च पीतकल्मषः यज्ञशिष्टा मृद्भुजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्त्ययज्ञस्य कृतोऽन्य कुरु सत्तम एवं बहुविद्या यज्ञा वितता ब्रह्मणो मुखे कर्म जान्विधि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमया यज्ञात् ज्ञानयज्ञ परन्तप सर्वं कर्माखिलां पार्थ ज्ञाने परिसमाप्यते तद्विधि प्रणिपातेन परिप्रशेन सेवया उपदिक्षन्ति ते ज्ञानं ज्ञानेन नस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान् शेषेण दक्षस्यात्मान्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथैधांसि सम्यक्नोऽग्निर्भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वे कर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धकालेनात्मनि विन्दति श्रद्धावा लभते ज्ञानं तत्परसमितेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति यज्ञश्चाश्रद्धधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणि ज्ञानसञ्चीन संशयम् आत्मवन्तं न कर्माणि वदन्ति धनञ्जय तस्माद् ज्ञानसम्भूतं मृत्सं ज्ञानसिनात्मनः चित्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ओम तत्सदिति श्रीमद्भगवद्गीता शुक्लस्तुगं विद्यायोगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञान कर्म संन्यास योगो नाम चतुर्थोऽध्यायः श्रीकृष्णार्पणमस्तु हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत् I will read. अर्जुन उवाच I will read. सन्न्या- She's reading. No, she's reading. Let her read. She started. Yeah, yeah. सन्न्यासं कर्मणं कृष्ण पुनर्योगं च संससि यच्छ्य यत्नेरकं तन्मे ब्रूहि सुनिश्चितम् श्रीभगवान् उवाच सन्न्यासः कर्मयोगश्च निष्क्रियः सकराबुभौ तयोस्तु कर्म
कर्म योगो विशिष्यते। ज्ञेयः च नित्यसन्न्यासी यो न द्वेष्टि न काञ्चति। निर्द्वन्द्वो हि महाबाहो बन्धत्सु प्रमुच्यते। सांख्ययोग पृथक् बाला प्रवदन्ति न पण्डिताः। एकमप्यात् स्थितः सम्यग् उभयो विन्दते फलम्। यत्सांख्यैः प्राप्यते स्थानं तद्धोगम्यते। एकं सांख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहु दुःखमाप्तुमयोगतः। योगयुक्तो मुनिर्ब्रह्मन् चिरेणाधिगच्छति। योगयुक्तविशुद्धात्मा विजितात्मा जितेन्द्रियः। सर्वभूतात्मा कुर्वानपि न लिप्यते। नैव कश्चित् करोमीति युक्तमन्यते तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जङ्घन् श्रवन् गच्छन् स्वपन् श्वसन् प्रलापन् सृजन् गृह्णन् निमिषन्नपि इन्द्रियाणि इन्द्रियार्थासु वर्तन्ते। ब्रह्मण्यं कर्माणि संगत्वा करोति यः लिम्नं स पापेन पत्रमवसः। कायेन मनसा बुद्ध्या कवलेरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वा शुद्धये। युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा संन्यासं वसि कर्मफलं संयोगं स्वभावस्तु प्रवर्तते। कर्म न चैव सकृतं विभुः। अज्ञानेनावृतं ज्ञानं तेन मोहः। ज्ञानेन तु तदज्ञानं येषां नासीतमात्मनः। तेषामादित्यमवज्ज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तद्निष्ठास्तत्परा गच्छन्त्यः पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः। विद्याविनयः मणो गभीरस्ते तुनि चैवश्च पाके च पंडिताः समदर्शिनः। इहेव त्यजितः सर्गो यशं साम्ये स्थितं मनः। निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः। न प्रहृष्यत् नोदीजेत् प्राप्य च प्रियं। स्थिरबुद्धिरसमूढो ब्रह्मविद ब्रह्मणि स्थितः। ब्रह्मस्पर्शस्वशक्तात्मा विन्दत्यात्मनि यत् सुखं। स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते। ये हि स्पर्शज्जा भोगा दुःखयोनय एव ते अद्यन्तवन्तः कौन्तेय न ते सुरमते। सकृतिहेव यः सोढुं शरीरविमुख्याणातुं काम क्रोध भवं वेगः स सुखी नरः। यन्तोः सुखोत्तराराम तथान्त ज्योतिर्योगी ब्रह्म निर्वाणं ब्रह्मभूतो धिगच्छति। लभन्ते ब्रह्म निर्वाणं ऋषयः क्षीणकल्मषाः। छिन्नद्वैधा यतात्मानः सर्वभूतहिते रताः। कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्म निर्वाणं वर्तते विदितात्मानं। स्पर्शं कृत्वा बहिर्ब्रह्मश्चक्षुश्चैवान्तरे भ्रुवोः। प्राणपानौ समे कृत्वा नासाभ्यन्तरचेन्द्रिययमनो बुद्धिः मुनिर्मुख्यपरायणाः। ते च भयक्रोधो यः सदा मुक्त एव सः। मुक्तरं यज्ञतपसं सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां शान्तिमुच्यते।
ओम तस्सैति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्या योग शास्त्रे श्री कृष्ण अर्जुन संवादे कर्म संन्यास योग नाम पंचमोऽध्याय। हरि ओम तत्सत्। हरि ओम तत्सत्। छठा पढ़ लूं? हाँ? 6 चैप्टर पढ़ लूं? अच्छा ठीक है। ओम श्री परमात्मने नमः। अथ षष्ठमोऽध्यायः। श्रीभगवानुवाच अनाश्रित कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी योगी च न निरग्निर्न चाक्रियः। यं सन्न्यासमिति प्राहुर्योगं तं विद्धि पाण्डव। न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन। आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते। योगारूढस्य तस्यैव शमः कारणमुच्यते। यदा हीनेन्द्रियार्थेषु न कर्मस्वनुषञ्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते। उद्धरेदात्मनात्मानं नात्मानमवसादयेत्। आत्मैव ह्यात्मनो बन्धुर् आत्मैव रिपुरात्मनः। बन्धुरात्मानात्मनस्तस्य येनात्मैवात्मना जितः। अनात्मानस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। जिदात्मनः प्रशान्तस्य परमात्मा समाहितः। शीतोष्णसुखदुःखेषु तथा मानापमानयो। ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः। युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चना। सुहृन्मित्रार्युदासीन मध्यस्थदेष्वबन्धुषु। साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जीत सततमात्मानं रहसि स्थितः। एकाकीयत चित्तात्मा निराशीरपरिग्रह। शुचौ देशे प्रतिष्ठाप्य स्थिरमानसनमात्मना। नात्युचितं नादिनीचं चैलाजिनकुशोत्तरं। तत्तैकाग्रं मनः कृत्वा यदचित्तेन्द्रियक्रियः। उपविश्यासने युज्ञा योगमात्मविशुद्धये। समं कायशिरो ग्रीवं धारयन्नचलं स्थिरा। सम्प्रेक्ष्य नासिकाग्रं संदिशज्ञानवलोकयन्। प्रशान्तात्मा विगतिर्भिर्ब्रह्मचारिव्रते स्थितः। मनः संयम्य मच्चित्तो युक्त आसीत मत्परः। युञ्जनेवं सदात्मानं योगी नियतमानसा। शान्तिं निर्वाणपरमां मत्सा संस्थाधिगच्छति। नाश्यस्तनस्तु योगोऽस्ति न चैकान्तमश्नदा। न चादिस्वप्नशीलस्य जाग्रतो नैव चार्जुन। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु। युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यथा विनियतं चित्तमात्मेन्यवावतिष्ठते। निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा। यथा दीपो निवातस्थो नेङ्कते सोमपास्मृता। योगिनो यदचित्तस्य युञ्चतो योगमात्मना। यत्रो परमदे चित्तं निरुद्धं योगसेवया। यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति। सुखमात्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं। वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वदा। यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः। यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते। तं विद्यात् दुःख
दुःख संयोग वियोगं योगसञ्चितं स निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामां त्यक्त्वा सर्वान् शेषदा मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैरुपमरमेद् बुद्ध्या धृति गृहीतया आत्मसंस्तमनः कृत्वा न किञ्चिदपि चिन्तयेत् यदो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियमैस्तदा आत्मानेव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जनेवं सदात्मानं योगी विगतकल्मषा सुखेन ब्रह्म संस्पर्श मत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शना यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थिता सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपमेन्य सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः श्री अर्जुन उवाच योऽयं योगस्त्वया प्रोक्त साम्येन मधुसूदन एतस्वाहं न पश्यामि चञ्चलत्वा स्थितं स्थिरां चञ्चलं हि मनः कृष्ण प्रमादि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिवधु सुदुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गुह्यते असंयदात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायदा अर्जुन उवाच अयदि श्रद्धयोपेदो योगाचरितमानसा अप्राप्य योग संसिद्धिं कां गतिं कृष्ण गच्छति गच्छिन्नो भयविभ्रष्ट छिन्नाभ्रमिव नश्यति अप्रदिष्टो महाबाहो विमूढो ब्रह्मणः पदि एतन्मे संशयं कृष्ण चेतुमर्हस्य शेषदा त्वदन्य संशयस्यास्य चेतान्यहुपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाश्चत्यस्त विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तादगच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समा शुचिनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एदन्ति दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूय संसिद्धो कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यव्यशोभिस जिज्ञासुरभियोगस्य शब्दब्रह्मादिवर्तते प्रयत्नान्यतमानस्तु योगी संशुद्धकिल्बिषः अनेकजन्म संसिद्ध सतो याति पराङ्गतिं तपस्वी बोधिको योगी ज्ञानिभ्योऽभिमतोऽधिका कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मदः ओम तत्सदि श्रीमद्भगवद्गीतासुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम योगो नाम षष्ठमोऽध्यायः। ओम तत्सदि ओम तत्सदि ओम तत्सदि। Shravan will chant 8. हाँ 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 मैं हूँ। कौन सा अध्याय पढ़ूं? सातवां अध्याय। ठीक है, पढ़ते हैं।
हाँ, एक मिनट। ओम श्री परमात्मने नमः। अथ सप्तमोऽध्याय। श्री भगवान वाच मया शक्तमना पार्थ योगं युञ्जन्मदाश्रय असस्यं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्यामि अशेषतः यज्ञाता नेह भूयो न ज्ञातव्यवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धे यततापि सिद्धानां कश्चिन्नाम वेत्ति तत्त्वतः। भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहंकारमित्यं मे भिन्ना प्रकृतिरष्टधा। अप्रेमित स्वतन्यां प्रकृतिं विद्धि मे परां जीवभूता महाभावो एदं धारते जगत्। एतद्योनीनि भूतानि सर्वाणि इत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभाषमि शशिसूर्यो प्रणव सर्वेदेषु शब्दखे पौरुषं पुण्यं गन्धं पित्थं च तेजश्चास्मि विभावसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विधि प्रार्थनात्मं बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवन्तां चाहं कामरागविवर्जितं धर्माविरोधो भूतेषु कामोऽस्मि भरतस्व एचैव सात्विका भावा राजस्तामसाश्चे मत एव चित्तान् विद्धि न त्वं तेषु ते मयि त्रिविर्गुणमयर्भावेर् एभिः सर्वमदं जगत् मोहितं नाभिजानाति मामेव परमव्यं देवी होषा गुणमयी मम माया दुरतया मामये प्रपद्यन्ते माया में तां तरन्ति ते न मां दुष्कृतिनो मूढा प्रवदन्ते नराधमा माया प्रहद्ज्ञाना आसुरं भावमाश्रिता चतुर्विधा भजन्ते मां जना सुकृतो अर्जुन अर्थो जिज्ञासु यथार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्त एक भक्तिर्विशिष्यते प्रियो हि ज्ञानिन्योत्यर्थम् अहं स च मम प्रिय उदारा सर एवेते ज्ञानी तात्म में मतम आस्थित सही युक्तात्मा मामे मानुतमां गतिम बहुनाम जन्नामन्ते ज्ञानवान मां प्रपद्यते वासुदेव सर्मेति समात्मा सुदुर्लभ कामे स्ते हत ज्ञाना प्रोदन्त न देवता हम तम नियम आस्थाय प्रकृत्या नियता स्वया यो यो याम याम तनु भक्त श्रद्धा चित्तुमिच्छति तस्य तस्य चलं श्रद्धं तामेह विदामहम् सतया श्रद्धया युक्त तस्य राधन्मीयते लभते च ततः कामान् मेव विहितानि तान् अंतवन्तु फलं तेषां तद्वत् लभ्येदसां देवान् देवजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं भक्तिमापन्नं मन्यते मां बुद्धय परं भावमय जानन्तो ममावयमनुनुत्तमम् नाम प्रकाश सर्वश योग माया समावृत मूढ़ोऽयं नाभिजानाति लोको मां जमाव्यं वेदहं संततानि वर्तमानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमयेन भारत सर्वभूतानि समूहं सर्गे यान्ति परन्तप येषां त्वं गतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रता जरामरण मोक्षाय मामाश्रित्य यतन्ति ये ते वरं तदुदिकृत्सनम् अध्यात्मं कर्म चाखिलम् साधिभूतादि देवं मां साधियज्ञं च ये विदु प्राणकालेऽपि च मां ते विदुरुक्तचेतसः ओम तस्दिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे ज्ञान विज्ञान योगो नाम सप्तमो अध्यायः। ओम श्री कृष्णार्पणमस्तु। हरि ओम तत्सत्। ओम श्री परमात्मा ओम श्री परमात्मने नमः। अथ षष्ठमोऽध्यायः। अर्जुन उवाच किं तद् ब्रह्म किम् अध्यात्मं किं कर्म पुरुषोत्तमम् अधिभूतं च किं गोत्रम् अधिदेवं किमुच्यते अधियज्ञः तं गोत्र देहेऽस्मिन् मधुसूदन
प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मपि। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावाध्यात्ममुच्यते। भूतभाव भवकरो विसर्गः कर्मसङ्गितः। अधिभूतं च किं क्षरो भाव पुरुषस्ताति माम्। अधियज्ञहमेवार्थो देहे देहवृताम्बर। अन्धकाले त्वनावृत्ति क्षमामेव स्मरन् मुक्तकलेवरन्। यः प्रयाति त्यजन्ते मद्भावं याति नास्ति संशयम्। यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरन्। तं तमैवैति कौन्तेय सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च। मय्यर्पिता मनो बुद्धिर्मामे वेशस्य संशयम्। अभ्यासयोगयुक्तात्मा युक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं यादि पार्थानुचिन्तयन्। कविं पुराणामनुशासितारं मनोहनीया समनुस्मरेद्य। सर्वस्य दातारमिचिन्त्य रूपमादित्यवर्णं तमसः परस्तात्। प्रयाणकाले मनसाचलेन भव्यायुक्तो लोकबलेन चैव। ध्रुवोरमध्ये प्राणमावेश सम्यक् सतं परं पुरुषमुपैति दिव्यम्। यदक्षरो वेदविदन्तो यदन्ति विशन्ति अज्ञातमविद्ययो वीतराग। यदश्चन्दो ब्रह्मचर्यं चरन्ति तत्ते परं संग्रहेण प्रवक्ष्ये। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च। मूर्धन्याध्यायात्मनः पार्थ प्राणमासित योगधारणाम्। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन्। व्यप्रयाति त्यजन्ते मां सयाति परमां गतिम्। अनन्यचेता सततं परं यो मां स्मरति नित्यशः। तस्याहं सुलभः पार्थ नित्ययुक्तास्य योगिनः। मामुपेत्य पुनर्जन्म दुःखालयमनाश्रित शाश्वतं नाप्नुवन्ति त्यजन् महात्मानं संसिद्धिं परमां गतिम्। अब्रह्मा भुवनालोकः पुनरावर्तिनोऽर्जुन। मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते। सहस्रयुगपर्यन्तमहर्यद्ब्रह्मणो विदुः। रात्रिं युगसहस्रान्तं तेहुरात्रविदुर्जनः। अव्यक्ताद्व्यक्तः सर्व प्रभवन्त्यः रागमे। रात्यागमे वश प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके। बोधग्रामसमेवायं भूत्वा प्रलीयते। रात्यागमे वश पार्थ प्रभवन्त्यः रागमे। परस्तस्मात् भावोऽन्यो व्यक्तो व्यक्तसनातनः। यस्य सर्वेषु भूतेषु नश्यस्तु न विनश्यति। अव्यक्तोऽक्षर इत्युक्तस्तमाहुः परमां गतिम्। यं प्राप्य मां निवर्तन्ते तद्धाम परमं मम। पुरुषः स परब्रह्म भक्त्या राजश्रयलभ्यस्त्वनन्यया। यस्वान्तः शान्तिभूतानि येन सर्वमिदं ततम्। यत्र काले त्वनावृत्तिं चैव योगिनः प्रयातायान्ति तं कालं। वक्ष्यामि यत् भरतर्षभ। अग्निर्ज्योतिरलः शुक्लशनमासा उत्तरायणम्। तत्र प्रयाता गच्छन्ति
ब्रह्म ब्रह्मविदो जनः धूमो रात्रिसदा कृष्ण सन्मासा दक्षिणायनं तत्र तत्र चान्द्रमसं योगी प्राप्य निबध्यते शुक्लकृष्णे गतिः ते जगत् शाश्वते मते एकया यात्यनावृत्ति मन्यया वर्त्यते पुनः नैत्रे स्थिते पार्श्वचानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु भूतेषु कालेषु योगयुक्त भवार्जुन वेदेषु यज्ञेषु तपसु चैव दानेषु यत् पुण्यफलं प्रतिष्ठम् अतीति तत्सर्वमृदं विदित्वा योगी परं संग्रहेण प्रवक्ष्ये। ओम तत्सदि तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्म योगो नाम अष्टमोऽध्यायः। हरि ओम मैम can I chant 9? Yeah, sure. ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः। श्री भगवान उवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यः सूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभा राजविद्या राजगुह्यं पवित्रमिदोत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अस्य ददाना पुरुषा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसारवर्त्मनि मया ततमितं सर्वं जगत् व्यक्तमूर्तिना मत्सानि सर्वभूतानि मश्ना न चाहं तेष्वस्थितः न च मस्तानि भूतानि पश्य मे योगमैश्वरम् भूतब्रह्म च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गौमहान् तथा सर्वाणि भूतानि मस्तानि उपधारणान् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामेकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मां तानि कर्माणि पश्य निबध्नन्ति धनञ्जय उदासीन अवशं प्रकृतेर्वशेषु कर्मसु मया दीक्षेन प्रकृति सूयते सचराचरं हेतुनानेन कौन्तेय जगद्वि परिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्दो मम भूता महेश्वरम् मोक्षमोक्षकर्माणां मोक्षज्ञानविचेतसः राक्षसीं मां सुनिच्चैव प्रकृतिं मोहिनीक्षितः महात्मानस्तु मां भक्त्या दैवीं प्रकृतिमाश्रितं भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यदतश्च दृढव्रतः नमस्यन्तश्च मां दिव्यं भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये ये जन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं क्रतुरहं यज्ञः सदाहमहमौषधं मन्त्रोऽहमेवाज्यम् अहम् अग्निरहं कुतं पिताहमस्य जगतः माता दाता पितामहः वेद्यं पवित्रम् ओंकार ऋक्सामा यजुरेव च गतिर्भर्ता प्रभु साक्षी निवास शरणं सुहृत् प्रभव प्रलयस्तानां निदानां बीजमव्ययम्
तपाम्यहं वर्षं निगृह्णां युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहम् अर्जुन त्रैविद्या सोमपा भूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रापयन्ते ते पुण्यमासाद्य सुरेन्द्रलोक मश्नन्ति दिव्यादिविदेवलोकभोगान् ते तं भुक्त्वा स्वर्गलोकं विशानं क्षीणे पुण्यमर्त्यलोकं विशन्ति एवं त्रयीधर्ममनुप्रपन्नां गतागतिं कामकामा लभन्ते अनन्या चिन्तयन्तो मां ये जनां पर्युपासते अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्यां नियुक्तानां योगक्षेममहम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्वितः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनात्यश्च वन्दिते यान्ति देवव्रतां देव प्रचिन्यान्ति पितृव्रतः भूतानि यान्ति भूतेज्य यान्ति मद्याज्जिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतं मश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि तथासि यद्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलेरेवं मोक्षसे कर्मबन्धने संन्यासकर्म योगयुक्तानां विमुक्तो मामुपेष्यसि समोऽहं सर्वभूतानां भूतेषु न मे द्वेषोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अभिचेत्सु दुराचार भजते मामनन्यभाक् साधुरेव समन्तव्यम् सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वशान्तिं दिगच्छति कौन्तेय प्रतिजानीहि न मे भक्त्या प्रयच्छति मानि पार्थ व्यपाश्रित्य देऽपि स्योपापयोनयः श्रियो वैश्यसता शूद्रं सेऽपि यान्ति परां गतिं किं पुनर्ब्राह्मणः पुण्य भक्त्या राजर्षयस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व मां मन्मना मनवद्भक्ता मद्याजीना मां नमस्कुरु मामेव शशियुक्तात्मा आत्मानं मत्परायण ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः। ओम तत्सदिति। हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्। I can tell. Very nice, Shravan. Really amazing. 2 chapters. Thanks to Krishna Bhagwan ji. Thanks to Auntie. Thanks to your family and thanks to Krishna. Thanks to Krishna. I'll chant 10. 10, yeah, okay. Yeah. ओम श्री परमात्मने नमः। अथ दशमोऽध्यायः। श्री भगवानुवाच भूय एव महाबाहो शृणु मे परमं वच यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणा प्रभवं न महर्षय अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमर्थ्येषु
सर्वपापै प्रमुच्यते बुद्धिर्ज्ञानमसम्मोह क्षमा सत्यं दमः शमा सुखं दुःखं भवो भावो भयं चाभयमेव च अहिंसा समता तुष्टिस्तपो दानं यशो यशः भवन्ति भावा भूतानां मत्त एव प्रदग्विदा महर्षय सप्त पूर्वे चत्वारो मनवस्तदा मद्भावा मानसा जाता येषां लोक इमा प्रजा एतां विभूतिं योगं च मम यो वेति तत्त्वदा सोऽविकम्पेन योगेन युज्यते नात्र संशय अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विता मच्चित्ता मद्गद प्राणा बोधयन्त परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थ महमज्ञानजं तमा नाशयाम्यात्मभावस्तु ज्ञानदीपेन भास्वदा अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यामधिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तदा हसितो देवलो व्यास स्वयं चैव ब्रवीषि मे सर्वमेतदं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवानदानवा स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तमा भूतभावन भूदेश देवदेव जगत्पदे वक्तुर्मर्हस्य शेषेण दिव्या आत्मविभूतया याभिर्विभूतिभिर्लोकानिमास्त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिं स्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृदं श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या आत्मविभूतयः प्राधान्यत कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थिता अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानमहं विष्णुर्ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानस्मि वासवा इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहं पुरोदसां च मुख्यं मां विद्धि वार्त बृहस्पतिं सेनानीनामहं स्कन्द सरसामस्मि सागरा महर्षीणां भृगुरहं गिरामस्मेकमक्षरं यज्ञानां व्यभजज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चश्रवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनुनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्प सर्पणामस्मि वासुगी अनन्दश्चास्मि नागानां वरुणो यादसामहं पितॄणाम रम्या चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनपावतामस्मि रामशस्त्रभृतामहं श्लषणामगरश्चास्मि स्तोत्रसामस्मि जानवी सर्गाणामादिरन्धश्च
च मद्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादप्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वसामासिकस्य च अहमेवाक्षयः कालो दाताहं विश्वतो मुखः सर्वहरश्चाह मुद्भवश्च भविष्यतां कीर्तिश्रीर्वाक्च नारीणां स्मृतिर्मेता त्रिदिक्षमा बृहल्सामा तथा साम्नां गायत्री छन्द्रसामहं मासानामार्गशीर्षोः मृत्यूनां कुसुमाकरा द्युतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं ऋषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनामप्यहं व्यास कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषितां मौनं चैवास्मि गुह्यानां ज्ञानं जानवताहमम् यच्चाभि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यस्यान्मया भूतं चराचरम् नान्दोऽस्ति मम दिव्यानां विभूतीनां परन्दभ एष तु देशप्रोक्ता विभूतेर्विस्तरो मया यद्यद्विभूतिमल्सत्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृष्णं मेकांशेन स्थितो जगत् ओम तत्सदि श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विबोधियोगो नाम 10मोऽध्यायः। ओम तत्सदि ओम तत्सदि ओम तत्सदि। ओम श्री परमात्मने नमः। अथ एकादशोऽध्यायः। अर्जुन उवाच मदनुगृह्य परमं गुह्यमध्यात्मसंगीतं यत्युक्तं पचस्तेन मोहोऽयं विगतो मम भावप्ययो हि भूतानां श्रुतौ विस्तरसो मया त्वतः कमलपत्राख्यमः माहात्म्यमपि चाव्ययम् एवमेतद्यथा तत्थ त्वमात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूप मे ईश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभु योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्री भगवान उवाच पश्यामि पार्थ रूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतानि च पश्यादित्यान् वसून् रुद्रानिश्चैनं मरुतस्तथा बहून्यद्रष्टुपूर्वाणि पश्याश्चर्याणि भारत इहेकस्तं जगत्कृष्णं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुं मनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमेश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् मोहयोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमेश्वरम् अनेकवक्त्रनयनमनेकदद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानौकोधतायुधम् दिव्यामालम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवमनन्तं विश्वतोमुखं देवी सूर्यसहस्रस्य भवेद्युगपदुत्थिता
यदि भासदृशी सा स्याद्भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृष्णं प्रविभक्तमनेकथा अपश्य देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो इष्टो रोमा धनञ्जयः प्रणम्य शिरसा देवं पुताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवं स्तव देवदेहे सर्वं तथा भूताविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थमृषिश्च सर्वानुरङ्गाश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वं सर्वतोऽनन्तरूपम् नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिन्मगादिनं चक्रणं च तेजो राशिं सर्वतो दीप्तमन्तं पश्यामि त्वं दुर्निरीक्ष्यं समन्तदीप्तानलकधूतिमप्रेमयम् त्वमक्षरं परमं वैदितव्यं त्वमस्य विश्वस्य परं निधानम् त्वमव्ययः शाश्वत धर्मगुप्ता सनातन सत्वं पुरुषो मतो मे अनादिमध्यन्तमनन्तवीर्यमनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वं दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् धावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशाश्च सर्वाः द्रष्टाद्भूतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वं सुरसङ्गविशान्ति कचिदभीतः प्रजलयो गुणान्ति सत्युतुकत्वा महर्षिसिद्धसङ्घाः स्तुवन्ति त्वं स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो च साध्या विश्वसिनौ मारुतश्चोष्मपाश्च गन्धर्व्यख्यासुरसिद्धसङ्घा विख्यन्ते त्वं विस्मितश्चैव सर्वेः रूपं महत्ते बहुवक्त्रनेत्रं महाबाहुरुपादम् बहुदरं बहुद्रष्टाकरालं द्रष्टालोकाः प्रव्यथितास्तथाहं नभः स्पृशं दीप्तमनेकवर्णं व्यतात्मनं दीप्तविशालनेत्रं द्रष्टा हि त्वं प्रव्यथितान्तरात्मा धृतिं न विन्दामि समं च विष्णु द्रष्टाकरालानि च ते मुखानि द्रष्टेव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवस्य जगन्निवास अमी च त्वं धृतराष्ट्रस्य पुत्राः सर्वे सहेवामनिपालसङ्घे भीष्मो द्रोणाः सुतपुत्रस्तथासौ सहस्मदीयैरपि योद्धमुख्यैः व्यक्त्राणि ते त्वरमाण विशान्ति द्रष्टा करालानि भयानकानि क्वचिद्लग्ना दशनान्तरेषु सदृश्यन्ते सुन्नीतैरुतमाङ्गे यथा नदीनां बह्वुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा त्वमामि नरलोकवीरा विशान्ति वक्त्राण्यभिविज्ज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशान्ति नाशाय समृद्धवेगः तथैव नाशाय विशान्ति लोकाश्च अपि वक्त्राणि समृद्धवेगः ललिहसे ग्रसमानः समन्तलोकान् समग्नवदन्यज्वलब्धिः रजोभिरपूर्य जगत्समग्रं भासस्तवोग्रः प्रेतपन्ति विष्णु आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तं। श्री भगवान उवाच
कालोऽस्मि लोकक्षयकृतो प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वं न भविष्यन्ति सर्वे ये स्थिताः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयेवेते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तयन्यानपि योधवीरान् मया हस्तं सत्त्वं च हिमव्यथिष्ठा युद्धस्व जेतासि रणे सपत्रान् संजय उवाच एतच्च श्रुत्वा वचनं केशवस्य कृताञ्जलिवेपामानः किरीटी नमस्कृत्वा भूय एव कृष्णं सदगदगदं भीतभीतः प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकृत्या जगत्प्रविश्यत्यनुरज्यते च आख्यांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घः कस्माच्च तेन नमरेत् न महात्मन् गिर्यसि ब्रह्मणोऽप्याधिकर्त्री अनन्तदेवस्य जगन्निवास त्वमक्षरं सदा सतत्परं यत् तमादिदेवः पुरुषः पुराणस्त्वमस्य विश्वस्य परं निधानम् वेतासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्वोमग्निवरुणः शशाङ्काः प्रजापतिस्त्वं प्रपीतामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यमतविक्रमसत्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसवं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यचावहासर्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽथवाप्यच्युतस्तत्समाख्यं तत्क्षामये त्वामहमप्रेमयम् पितासि लोकस्य चराचरस्य त्वमस्य पूजश्च गुरुर्गरीयान् न त्वत्समोऽस्त्याभ्यधिकः कृतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभावम् तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमेडम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियार्हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवस्य जगन्निवास किरीटिन्मगादिनं चक्रहस्तमिच्छामि त्वां द्रष्टुमहं तथैव तनेव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवान् उवाच मया प्रसत्रेण तवार्जुनादं रूपं परं दर्शितमात्मयोगात् तजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न द्रष्टुपूर्वम् न वेदयज्ञाध्ययनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्नोः एवं रूपः शक्य अहं त्रिलोके द्रष्टुं त्वदन्येन कुरु प्रवीर मा ते व्यथा मा च विमूढभाव द्रष्टारूपं घोरमि दृढममेदम् व्यपेतभिः प्रतिमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्यम् संजय उवाच इत्थर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः
आश्वासयामास च भीतमेनं भूत्वा पुनः सम्यवपुर्महात्मा। अर्जुन उवाच दृष्ट्वा मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृतः सचेतः प्रकृतिं गतः। श्रीभगवान् उवाच सौदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देव अपश्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। नाहं वेदैर्न तपसा न दानेन च न च चेज्यया शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म मत्परमो मद्भक्ताः सङ्गवर्जिताः निवेरः सर्वभूतेषु यः स मामेति पाण्डव। ओम तस्ते श्रीमद्भगवद गीता उपनिषत्सु ब्रह्म विद्या योग शास्त्र श्री कृष्ण अर्जुन संवादे विश्व रूप दर्शन योग नाम एकादश अध्याय। हरि कृष्ण। ओम श्री परमात्मने नमः। अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सतत युक्ता ये भक्त सत्यं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्री भगवान् उवाच मया विश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयेपेतस्ते मे तमामताः ये त्वक्षरमधीर्ष्यमव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमाचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषामव्यक्ता चेतसाम् अव्यक्ता हि गतिर्दुःखं देहे बाधभिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते येषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरत्पार्थ मया वेशितचेतसां मयैव मन अध्यत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मयैव अत ऊर्ध्वं न संशय अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो ममि च छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथेतप्यसक्तोऽसि कर्तुं मध्योगमाश्रिताः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासाच् ज्ञानाद् विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागच्छन्ति अनन्तरम् अद्वेष्टा सर्वभूतानां मित्रेह करुणा एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मयार्पितमनोबुद्धिर्यो मद्भक्तः स मे प्रियः यस्मानोऽधीजते लोको लोकानोऽधीजते च यः हर्षमर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः
अनपेक्ष्य शुचिर्दक्ष्य उदासीनो गन्तव्यथः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काञ्क्षति शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः समः शत्रुः च मित्रे च तथा मानापमानयोः शीतोष्ण सुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मुनि सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमन्मे प्रियो नरः ये तु धर्ममुतोमिदं यथक्तं पारुपासते श्रद्धानामतपरमा भक्तोस्तेतीव मे प्रियाः। ओम तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्या योग शास्त्रे श्री कृष्ण अर्जुन संवादे भक्ति योग नाम द्वादश अध्याय। हरि ओम तत्सत्। हरि ओम तत्सत्। ओम श्री परमात्मने नमः। अथ त्रयोदश अध्याय। श्री भगवान उवाच इदं शरीरं कौन्तेय क्षेत्रमित्याभिधीयते एतद्यवेति तं प्राहुः क्षेत्रज्ञ इति तद्धिदेहि क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रज्ञयोर्ज्ञानं यतच्च ज्ञानं मतं मम तत्क्षेत्रं यच्च अदृक् यधिकारी यतश्च यत् स च यो यत् प्रभावश्च तत्समासेन मे शृणु ऋषिभिः बहुधा गीतं छन्दोभिर्विविधौ पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिः निश्चितैः महाभूतन्यहङ्कारो बुद्धिरव्यक्तचिन्मेव च इन्द्रियाणि दशेकं च पञ्चचेन्द्रियगोचराः इच्छा द्वेष सुखं दुःखं संगतश्चेतना धृतिः एतत् क्षेत्रं समासेत सविकारमुदाहृतम् अमानित्वमदमभित्वमहिंसा क्षान्तिरार्जवम् आचार्यपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनभक्तिस्वङ्घः पुत्रदारा गृहीदिषु नित्यं च समचित्तत्वमिष्टानिष्टोपपत्तिषु मयि यचानन्ययोगेन भक्तिरव्यभिचारिणि विविक्तदेशसेवित्वमरतिर्जन संसदीम् अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतच्च ज्ञानमिति प्रोक्तमज्ञानं यदतो न यथाम् ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञत्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्न सदुच्यते सर्वतः प्राणिपादं तत्सर्वतोऽखिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभूतैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतर्भर्तृ च तज्ज्ञेयं ग्रासिष्णु प्रभविष्णु च ज्योतिषमपि तज्ज्योतिस्तमसः परमुच्यते
ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्धि मद्भावयोपपद्यते प्रकृतिं पुरुषं चैव विद्धयनादि उभावपि विकारश्च गुणश्चैव विद्धि प्रकृति संभवान् कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुख दुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुक्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोष्य सद्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषः प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयो विजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये सांख्येन योगेन कर्मयोगेन च परे अन्ये त्वयमजानन्तः श्रुत्वा न येभ्यः उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः यवत् सञ्जायते कञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगं योगात्तद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनाशयन्तं यः पश्यति स पश्यति समं पश्यामि सर्वत्र समवस्थितमीश्वरं न हि नश्यत्मनात्मानं ततो याति परं गतिं प्रकृतेव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानमकर्तारं स पश्यति यदा भूतपृथग्भावमेकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वात् त्रिगुणात्वात् परमात्मयमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौख्यम्यादाकांक्षं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवानन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्या योग शास्त्रे श्री कृष्ण अर्जुन संवादे क्षेत्र क्षेत्रज्ञ विभाग योग नाम त्रयोदशोऽध्याय हरिओम तत्सत् हरिओम तत्सत् हरिओम तत्सत् कृष्ण थोड़ा लाइट दे दीजिए। ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः। श्री भगवान उवाच परमं भूयः प्रवक्ष्यामि ज्ञाननं ज्ञानमुत्तमं यज्ञत्वा मुनयः सर्वपरं सिद्धिमतो गताः इदं ज्ञानमुपाश्रित्य मम साधर्ममागताः सर्गेऽपि न पूजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहम् संभवः सर्वभूतानां तत्तो भवति भारत सर्वयोनिषु कौन्तेय मृतयः सम्भवन्ति याः
तासं ब्रह्म महद्धोनिरहं बीजप्रदः पिताः सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नान्ति महाबाहु देहे देहिनमभयम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनात्मयम् सुखसङ्गेन बध्नान्ति ज्ञानसङ्गेन चानघ रजोरगात्मकं विद्धि तृष्णसङ्गसमुद्भवम् तानि बध्नाति कौन्तेय कर्मसङ्गेन देहिनां तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादलस्यानिन्द्रियाभीष्टनिबध्नान्ति भारत सत्त्वं सुखे सञ्जयति रजः कर्माणि भारत ज्ञानमावृत्य तु तमः प्रसादे सञ्जयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वे द्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याधि विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणां समः स्पृहाः रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदं लोकं मलं प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनस्तमस्मि मूढो योनिषु जायते कर्मणः सकृत् स्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहतमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसा नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेति मद्भावं सोऽधिगच्छति गुणानेतानतीत्य त्रिन्देहि देहसमुद्भवन् जन्म मृत्यु जरा दुःखै विमुक्तो मृतमश्नुते अर्जुन उवाच कलिङ्गस्त्रीन् गुणानेतानतीतो भवति प्रभो किमाचारः कथं चेतं स्त्रीन् गुणानतिवर्तते श्री भगवान उवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काञ्चिति उदासीन बदासीन गुणयो न विचालयेत् गुणा वर्तन्त इत्येव योऽवतिष्ठन्ति निङ्घते सम दुःख सुख स्वास्थ्यः समलोष्टा समकश्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दास्तमसंस्तुतिः मानपामानयोस्तुल्यस्तुल्यो मित्ररिपक्षयोः सर्वारम्भ परित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्येन तान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहममृतस्य व्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य
कस्य च। ओम तस्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायोग शास्त्रे श्री कृष्ण अर्जुन संवादे गुण त्रय विभाग योगो नाम चतुर्दशोऽध्याय। हरि ओम तत्सत्। नहीं पढ़ रही। ओम श्री परमात्मे नमः। अथ पंचदशोऽध्यायः। श्री भगवान उवाच उद्धर्वमूलमध शाखामश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्च धर्मं प्रसितास्तस्य शाखा गुणा प्रबुद्धा विषयप्रबलाः अधश्च मूल्याननुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्य तथुपलभ्यते नान्तो न चादि न च सम्प्रतिष्ठा अश्वत्थमेन सुदृढमूलमसिंहशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गत्वा न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ता प्रसिद्धपुराणे निर्माणमोहाजितसङ्गदोष अध्यात्मनित्या विनिवृत्तकामः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैर्गच्छन्त मूढा पदं वयं तत् न तद्भासयते सूर्यो न शशाङ्क न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम मामिवांशो जीवलोके जीवभूतः सनातनः मनसष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चापि क्रामतीश्वरः ब्रूहि त्वेतानि संयाति वायुर्गन्धानि वासयत् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठायं मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढा नानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषाः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यदन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेज जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चग्नौ तत्तेजो विधिमामकं गामविश्य च भूतानि धारयाम्यहमेजसा उष्णामि च सधि सर्वा तमो भूत्वा रसात्मकः अहं विश्वानरो भूत्वा प्राणिनां देहमाश्रिताः प्राणपानसमायुक्तः पञ्चम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो अतः स्मृतिर्ज्ञानमोपहनं च वेदश्च सर्वैरहमेव विद्यो वेदान्तकृद्धेन विदेव चाहम् दिव्यमं पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कुटस्थक्षर उच्यते उत्तमः पुरुषः सत्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य विभक्ता वै ईश्वरः यस्मत्क्षरमतीतोऽहमक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वे भावन भारत इति गृह्यतमं शास्त्रमिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात्कृतकृत्यश्च भारत। ओम तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां शास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम पंचोदशोऽध्यायः। हरि ओम तत्सत्। ओम श्री परमात्मने नमः। अथ षोडशोऽध्यायः। श्री भगवान उवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वधायस्तप आर्जवम् अहिंसा सत्यमक्रोधस्त्यागः शान्तिरपेशुनं दया भूतस्वलोलुप्त्वम् आदर्भं ह्रीरचापलम् तेजः क्षमा धृतिः शोचमद्रोहो नातिमानितः भवन्ति सम्पदं देवीमभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च
अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं देवी सम्पदि मोक्षाय निबन्धाय सुरीमयमतम् मासु च सम्पदं देवीमभिजातोऽसि पाण्डवम् धुवि भूत सर्गो लोकेऽस्मिन् देव आसुर एव च देवो विस्तरसः प्रोक्त आसुरं पार्थ मे शृणु प्रभूतिं च निवृत्तिं च जनाना विदुरासुराः न शोचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहेतुकम् एतं दृष्टिमवष्टभ्य नष्टात्मान अल्पबुद्धयः प्रभवन्त्युग्र कर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदन्विताः मोहद गृहीत्वा सद्ग्राह्य प्रवर्तन्ते शुचिव्रताः चिन्तर्म परिमेवं च प्रलयन् तामुपाश्रिताः भोगपरमा एतावदिति निश्चिताः आसपाससतिर्बद्धा कामक्रोधपरायणाः ईहन्ति कामभोगार्थमन्ययन्नार्थं सञ्जयत् इदमध्यमये लब्धमिमं प्राप्यसे मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुर्हं निस्ये च परानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी अढोऽभिजनवानस्मि पुण्यस्ति सदृशी मया यक्षये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु चौः आत्मसम्भाविताः स्तब्धा धनमानमदन्विताः यजन्ते नाम यज्ञस्ते दम्भेनाभिधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामत्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं दूषितः क्रूरन् संसारेषु नराधमान् क्षिपाम्यजस्नमशुभनासुरीष्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मानि जन्मानि माम प्राप्येव कौन्तेय ततो यन्त्यधमां गतिम् विविधं नरकेशेदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यज्यत् एतैर्विमुक्तः कौन्तेय तमोद्वारे स्त्रीभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः सिद्धिमाप्नोति न सुखं न परां गतिम् तस्माच्च शास्त्रं प्रमाणं ते कार्यकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमर्हसि। ओम तत्सत्। श्रीमद्भगवद गीता सुब्रह्म विद्याय शास्त्रे संवादे देवासुर संवादि भाग योगो नाम षोडशोऽध्याय। हरि ओम तत्सत्।
ओम श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः। अर्जुन उवाच ये शस्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमहो रजस्तमः। श्री भगवान उवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्चब्दः स एव सः। यजन्ते सात्विका देवन् यज्ञरक्षांसि राजसाः प्रेतं भूतं यजन्ते तामसा जनाः अशस्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भकारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसाः मां चोयवन्तः शरीरस्थं तान् विद्ययासुरनिश्चयन् आहारसत्त्वपि सर्वस्य त्रिविधो भवति प्रियोः यज्ञस्तपस्तथा दानं तेषां वेदमिमं शृणु। आयुः सत्त्वबलोरज्ञ सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्य आहाराः सात्विकप्रियाः कटम्बललवणात्युष्णा तीक्ष्ण रुक्षविदाहिनाः आहारा राजसस्यष्टा दुःखशोकमयप्रदाः यतायामं गतरसं पूतिपारुषितं च यत् उचिच्छष्टमपि चामिध्यं भोजनं तामसप्रियम् काञ्चीभिर्यज्ञविधिद्रष्टा ये युज्यते इष्टव्यमेवेति मनः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् इच्छते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं विधिहीनमसृष्टानं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्ष्यते। देवाधिजगुरुप्रज्ञा पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शरीरं तप उच्यते। अनुदेगकरं वाक्यं सत्यं प्रियहितं च यत् शोधायाभ्यसनं चैव वर्मयं तप उच्यते। मनप्रसादः सम्यक्त्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्यः एतत्तपोमानसमुच्यते। श्रद्धया परया तप्तं तपस्तस्त्रिविधं नरेः अफलाकाङ्क्षिभिर्युक्तः सात्विकं परिचक्ष्यते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम् मूढग्राहेणात्मनो यत्पीड्या क्रियते तपः परस्येत् साधनार्थं वा तत्तामसमुदायतं दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं श्रुतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं श्रुतम् आदेशकाले तद् यद्दानं पात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदायतं
ॐ तत्सदिति निर्देशो ब्रह्मण स्त्रिविधाः स्मृताः ब्रह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुराः तस्मादो मृत्युदाह्यत्य यज्ञदान तपः क्रियाः प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनाम् तदित्यानाभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते हे पक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा स्वशब्दः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थायं सदित्येवाभिधीयते अश्रद्धया हुतं तत् दत्तं तपस्तप्तं कृतं च यत् उसीदेत्युच्यते पार्थ न च तत् प्रत्यनो यः। ओम तत्सदिति श्रीमद् भागवत गीता उपनिषद ब्रह्म विद्या योग शास्त्र श्री कृष्ण अर्जुन संवादे श्रद्धा त्रय विभाग योग नाम सप्तदशोध्याय। हरे कृष्ण हरे कृष्ण हरे कृष्ण। ओम श्री परमात्मने नमः। अथ अष्टोदशोऽध्यायः। अर्जुन उवाच संन्यस्य महाबाहु तत्त्वमिच्छामि वेदि